अथ श्रीसरस्वती स्तोत्रम्। ध्यानम्। ॐ सरस्वत्यै च विद्महे वागर्थायै च धीमहि तन्नो वाणी प्रचोदयात्। ॐ क्लीं वाङ्मूर्तये नमः। नमस्तुभ्यं वरे देवे वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवे वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुते स्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं। नमस्तुभ्यं वरे देवे वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवे वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां। वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुते स्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवे वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवे वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुते स्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं। सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुते स्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च। वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवे वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवे वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं। वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं। वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां। वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुते स्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुते स्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं। वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुते स्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं। श्लोकशैली सुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुते स्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। श्री सद्गुरु श्री त्यागराज स्वामिनः शिष्यया भक्तया पुष्पया कृतं श्री सरस्वती स्तोत्रम्।